पुनश्चाहं यदाभीमं रूपं कृत्वा हिमाचले स्वाहा रक्षांसि भक्षयिष्यामि मुनिना अन्तराणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्ति अन्नमूर्तये स्वाहा भीमादेवी विख्यातं तन्मे नाम भविष्यति यदारणाख्यत्रैलोक्ये महाबाधां करिष्यति स्वाहा तदाहं भ्रामरं रूपं कृत्वा सङ्केषट्पदं त्रैलोक्यसहितार्थायामधिष्यामि महाश्रमं स्वाहा भ्रामरजमानुलोकाः सदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा दानवोक्ता भविष्यति स्वाहा तदा तदावदेव्याहं करिष्यामि संशयम् ॐ स्वाहा। जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये एकादशः। नमो देवी महादेव्यै शिवाजय सुतन् नमः। नमः प्रकृते भद्रायै गीता प्रमदात्पदां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। ॐ भुवनेश्वर्यै विद्ये पांगाजय साजुधाजय सवाहनाजय अभिक्तय सपरिवाराजय सर्वमंगल विग्रहाजय कुंकुमाक्षर पुष्पैरभ्यर्थितं पूगे भरणागवल्लीतरद्वय संहितं सघृतं सधरुं सवस्त्रा सशूर्पा इमां दाडिमे भरणाः हरिं समर्पयामि नमस्कारः। सर्वं श्री एकादशाध्याय देवता प्रीयन्तां सर्वापराधनार्थं नमस्कारान् समर्पयामि। यावदा आवृत्या अभृगमोदयस्ते नमो ऊर्ये अथान सुतरा आभव। जय दुर्गे हरदुर्गे शिवदुर्गे सत्या संवेदमानस्य कामाः कलमुरलीरववादितगोदितगोकिलमन्दुलमन्दुरते विदितविडिन्द मनोहर పన్నెండవ అధ్యాయం శూలిని దుర్గాయ నమః. శూలిని దుర్గాయ నమః అనే శ్లోకంతో మొదలయ్యి ఎండవుతుంది 12వ అధ్యాయం.